ॐ नमो भगवते वासुदेवाय। नवमः स्कन्धः अथ विंशोऽध्यायः। श्रीशुक उवाच पुरोर्वंशं प्रवक्ष्यामि यत्र जातोऽसि भारत। यत्र राजर्षयो वंश्या ब्रह्मवंश्याश्च जज्ञिरे। जनमे जयो ह्यभूत्पूरोः प्रचिन्वांस्तत्सुतस्ततः। प्रवीरोऽथ नमस्युर्वै तस्माच्चारुपदोऽभवत्। तस्य सुद्युरभूत्पुत्रस्तस्माद्बहुगवस्ततः। संयातिस्तस्याहं याति रौद्राश्वस्तत्सुतः स्मृतः। ऋतेयुस्तस्य कुक्षेयुः स्थण्डिलेयुः कृतेयुकः। जलेयुः सन्ततेयुश्च धर्मसत्यव्रतेयवः। दशैतेऽप्सरसः पुत्रा वनेयुश्चावमः स्मृतः। घृताच्यामिन्द्रियाणीव मुख्यस्य जगदात्मनः। ऋतेयोरन्तिभारोऽभूत् त्रयस्तस्यात्मजा नृप। सुमतिर्ध्रुवो प्रतिरथः कण्वो प्रतिरथात्मजः। तस्य मेधातिथिस्तस्मात् प्रस्कण्वाद्या द्विजातयः। पुत्रो भूत्सुमतेरैभ्यो दुष्यन्तस्तत्सुतो मतः। दुष्यन्तो मृगयां यातः कण्वाश्रमपदं गतः। तत्रासीनां स्वप्रभया मण्डयन्तीं रमामिव। विलोक्य सद्यो मुमुहे देवमायामिव स्त्रियं। बभाषे तां वरारोहां भटैः कतिपयैर्वृतः। तद्दर्शनप्रमुदितः सन्निवृत्तपरिश्रमः। पप्रच्छ कामसन्तप्तः प्रहसन्लक्ष्मणया गिरा। का त्वं कमलपत्राक्षी कस्यासि हृदयङ्गमे। किं वा चिकीर्षितं त्वत्र भवत्या निर्जने वने। व्यक्तं राजन्यतनयां वेद्म्यहं त्वां सुमध्यमे। न हि चेतः पौरवाणामधर्मे रमते क्वचित्। शकुन्तलोवाच विश्वामित्रात्मजैवाहं त्यक्ता मेनकया वने। वेदैतद्भगवान् कण्वो वीर किं करवामते। आस्यतां ह्यरविन्दाक्ष गृह्यतामर्हणं च नः। भुज्यतां सन्ति नीवारा उष्यतां यदि रोचते। दुष्यन्त उवाच उपपन्नमिदं शुभ्रू जातायाः कुशिकान्वये। स्वयं हि वृणते राज्ञां कन्यकाः सदृशं वरम्। ओमित्युक्ते यथा धर्ममुपयेमे शकुन्तलां। गान्धर्वविधिना राजा देशकालविधानवेत्। अमोघवीर्यो राजर्षिर्महिष्यां वीर्यमादधे। स्वभूते स्वपुरं यातः कालेनासुतसासुतं। कण्वः कुमारस्य वने चक्रे समुचिताः क्रियाः। बद्ध्वा मृगेन्द्रांस्तरसा क्रीडति स्म स बालकः। तं दुरत्ययविक्रान्तमादाय प्रमदोत्तमा। हरेरंशांशसम्भूतं भर्तुरन्तिकमागमत्। यदा न जगृहे राजा भार्यापुत्रावनिन्दितौ।
शृण्वतां सर्वभूतानां खेवागाः शरीरिणी। माता भस्त्रा पितुः पुत्रो येन जातः स एव सः। भरस्वपुत्रं दुष्यन्त मावमंस्थाः शकुन्तलां। रेतोधाः पुत्रो नयति नरदेवयमक्षयात्। त्वं चास्य धाता गर्भस्य सत्यमाह शकुन्तला। पितर्युपरतेषोऽपि चक्रवर्ती महायशाः। महिमा गीयते तस्य हरेरंशभुवो भुवि। चक्रं दक्षिणहस्तेस्य पद्मकोशोऽस्य पादयोः। ईजे महाभिषेकेण सोऽभिषिक्तोऽधिराड्विभुः। पञ्चपञ्चाशतामेध्यैर्गङ्गायामनुवाजिभिः मामतेयं पुरोधाय यमुनायामनुप्रभुः। अष्टसप्ततिमेध्यास्वान् बबन्ध प्रददद्वसु। भरतस्य हि दौष्यन्ते रग्निः साची गुणेचितः। सहस्रं वदवसो यस्मिन् ब्राह्मणागा विभेजिरे। त्रयस्त्रिंशच्छतं ह्यस्वान् बद्ध्वा विस्मापयन् नृपान्। दौष्यन्तिरत्यगान् मायां देवानां गुरुमाययौ। मृगान् शुक्लदतः कृष्णान् हिरण्येन परिवृतान्। अदात्कर्मणि मसणारे नियुतानि 14। भरतस्य महत्कर्म न पूर्वे न परे नृपाः। नैवापुर्नैव प्राप्स्यन्ति बाहुभ्यां त्रिदिवं यथा। किरातहूणान् यवना नन्ध्रान् कंकान् खसान् छकान्। आब्रह्मण्यान् नृपांश्चाहन् म्लेच्छान् दिग्विजयेऽखिलान्। जित्वा पुरासुरा देवान् ये रसौकांसि भेजिरे। देवस्त्रियो रसां नीताः प्राणिभिः पुनराहरत्। सर्वकामान् दुदुहतुः प्रजानां तस्य रोदसी। समास्त्रिणवसाहस्रैर्दिक्षु चक्रमवर्तयत्। ससम्राट् लोकपालाख्य मैश्वर्यमधिराट् श्रियं। चक्रं चास्खलितं प्राणान् मृषेत्युपररामः। तस्यासन्नृपवैदर्भ्यः पत्न्यस्तिस्रः सुसम्मताः। जघनुस्त्यागभयात् पुत्रान् नानुरूपा इतीरिते। तस्यैवं वितथे वंशे तदर्थं यजतः सुतं। मरुत्स्तोमेन मरुतो भरद्वाजमुपाददुः। अन्तर्वत्न्यां भ्रातृपत्न्यां मैथुनाय बृहस्पतिः। प्रवृत्तो वारितो गर्भं सप्त्वा वीर्यमवासृजत्। तं त्यक्तुकामां ममतां भर्तृत्यागविशङ्कितां। नाम निर्वचनं तस्य श्लोकमेनं सुरा जगुः। मूढे भरद्वाजमिमं भरद्वाजं बृहस्पते। यातौ यदुक्त्वा पितरौ भरद्वाजस्ततस्त्वयम्। चोद्यमानासुरैरेवं मत्वा वितथमात्मजं। व्यसृजन् मरुतो बिभ्रन् दत्तोऽयं वितथेऽन्वये। ॐ जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे 20ोऽध्यायः।
श्रीकृष्णार्पणमस्तु।